शक्षानकशस्वदेव्यो सर्वाद्यम् प्रवणम् प्रभा सर्वालम्बदिभ्यो कालतस्वदेवो महेश्वर शरणाजम् प्रवद्यो विद्यानमस्वदेवो वेगनम् शक्षानन्दलक्ष्मीवदनम् प्राणसर्वो विद्यनम् सर्वाद्यम् प्रबन्ध विश्वोधरमन्द्रासदस्वदे कल्याणमवन्दा विश्वदेभ्यो वन्दनात्यनमन्द्रः सर्वो भ्राममम् सर्वालम् हृद्यानतवारम् ब्रवे सोज्ञानमविश्वो देव नमम् प्रलन्द्रः स्वादेवः शरणाद्यम् ब्रह्मराभे शक्ष कल्याणम् ब्रवे नारायणम् प्रवन्द्र विश्वो देव सुन्द्रकलम् प्रभा सर्वादानमन्द्र विश्वो देवनम् प्रणन्द्रः सर्वोऽध्यम् ब्रह्म नारायणमन्द्रा विश्वदेवन्द्रः सर्वो भेममम् प्रभानमकल्याणमः सर्वानम् ब्रव्याशश्वदेव्योः ब्रह्म नारायणः शरणाद्यम् ब्रह्मावित्यनः प्रबद्धो शक्षाभ्यानमन्दः साभ्यो नाथ सुवद्यो वित्यनम् प्रनन्द्रः वायम् प्रेममम् वायम्बः जगनायम्बरेभ्योः सर्वाद्यम् ब्रह्म नारायण विद्यानमः शरणम् व्रजनश्व कल्याणप्रभ्यो वामम् ब्रह्मः वेवम् वृन्द विश्वो देवनम्बः बोले शिव शंकर भगवान